अस्याम् ई-पाठशालायां भवतीनां च हार्दं स्वागतम्। अहमस्मि डॉक्टर अशोक थपलियालः, राष्ट्रीयसंस्कृतसंस्थान भोपालपरिसरतः। एतत् पूर्वं जन्मपत्रिका निर्माणविधि तथा च गृहवास्तुशास्त्रम् इति विषयम् अधिकृत्य सम्यक् रूपेण ज्ञानं सम्प्राप्तम्। अस्मिन् पाठे गृहवास्तु एवं च जन्मपत्रिका अनयोः सम्बन्धविषये तथा च गृहवास्तुनि जन्मकुण्डल्या महत्त्वविषये, तस्य आवश्यकताविषये, तत्र जन्मकुण्डलीतः गृहवास्तुनिर्माणे ग्राह्यतत्त्वानि कानि इति विषये भवन्तः सम्यक् रूपेण ज्ञानं प्राप्स्यन्ति। अस्मिन् पाठ्यक्रमे अनयोः सम्बन्धविषये तथा च दशान्तर्दशानुसारेण गृहप्राप्तिकालः, गृहप्राप्ति गृहसुखादि योगानां विषये च अस्मिन् पाठ्यांशे चर्चा भविष्यति। गृहवास्तुनिर्माणे जन्मकुण्डल्याः का आवश्यकता, किं च अस्य महत्त्वम् इति विषये किञ्चित् वच्मि। पूर्वमेव भणितम् अस्ति यत् वास्तुशास्त्रं तु भारतीयज्योतिषशास्त्रस्य समृद्धा विकसिता च शाखा अस्ति। अनयोर्मध्ये अङ्ग अङ्गे भावसम्बन्धो वर्तते। एतयोः द्वयोः शाखयोः उद्भवस्तु वैदिकसंहितासु सम्प्राप्यते। अनयोः विकासः भारतीयजीवनदर्शनेन अभिप्रेरितोऽस्ति। अनयोः प्रतिपाद्यविषयस्तु जीवने घटितघटनाक्रमस्य अध्ययनं चास्ति। अतः इमे शास्त्रे मिथा पूरके स्तः। वास्तुशास्त्रं जीवने घटितघटनानाम् अनुकूलतायाः प्रतिकूलतायाः वा कारणं वातावरणं स्वीकरोति। अतः इदं शास्त्रम् अस्माकं वातावरणे विद्यमानानां गुरुत्वशक्तिः, चुम्बकीय आकर्षणस्य, सौरशक्तिश्च समुचितेन प्रयोगेण मानवजीवनं प्रगतिपथं प्रति नयति। ज्योतिषशास्त्रं तु वातावरणस्यातिरिक्तं मानवस्य वंशानुक्रम कर्म कालानामपि महत्त्वं स्वीकृत्य जीवने शुभाशुभघटनानां कारणे तान्नपि परिगणयति। अतः ज्योतिषशास्त्रस्य दृष्टिकोणः व्यापको दरीदृश्यते। राजप्रासादे निवसन्तः कस्यापि नृपस्य केचन वंशजाः विजय समृद्धि सम्मानादिकं च प्राप्नुवन्ति, परञ्च तस्मिन्नेव प्रासादे तदग्रिमः वंशजाः पराजय कष्ट अपयशादिकं च लभन्ते। एतादृशानि उदाहरणानि विश्वस्य इतिहासपटले बहूनि सन्ति। एतादृशासु घटनासु एकस्मिन् एव भवने निवसन्तः एकस्मिन्नेव वंशे जायमानः नरः कालभेदेन मिथा विपरीतफलं प्राप्नुवन्ति। एवमेव आधुनिक आवासव्यवस्थानुसारेणापि बहुलतलयुक्तभवनेषु निवसन्तः परिवारः परस्परं विपरीतफलं प्राप्नुवन्ति। केचन सुखिनः केचन च दुःखिनः केन कारणेन सन्ति। वास्तुशास्त्रस्य परिधौ अस्योत्तरं न प्राप्यते, यतः वंशानुक्रमस्य, कर्मणः, कालस्य च विचारः इदं शास्त्रं न करोति। अस्योत्तरं केवलं ज्योतिषशास्त्रमेव दातुं शक्यते, यतः तत्र जन्मकुण्डलीमाध्यमेन नरस्य कर्मविपाकानुसारेण शुभाशुभयोगदशादयः ज्ञायन्ते। यदि वास्तुविचारसमये ज्योतिषस्य उत वा कुण्डल्याः विचारः न स्यात्, तदा मनुष्यस्य भूमिभवनादिसुखं कथं ज्ञायते। एवमेव शिलान्यास, गृहारम्भ, द्वारस्थापन, गृहप्रवेशादिमुहूर्तानां परिज्ञानं कथं भविष्यति। नूतनगृहे निवासीच्छुकः सुखं प्राप्स्यति न वा इति कथं ज्ञायते। एतादृशानां प्रश्नानां समुत्तरं केवलं ज्योतिषमेव ददाति। होराशास्त्रान्तर्गतं जन्मकुण्डलीद्वारा मनुष्यस्य शुभाशुभयोगः, यथा राजयोगः, निर्धनयोगः, शरीरहानियोगः, अरिष्टयोगः, भूमिसम्पत्तियोगः, वाहनयोगः, भवनसुखयोगादयः विविच्यन्ते। पुनश्च विंशोत्तरीप्रभृतिदशां माध्यमेन एतेषां शुभाशुभयोगानां प्राप्तिकालः ज्ञायते। तदनन्तरं गोचरविचारेण साम्प्रतिकशुभाशुभत्वं विचार्य मानवस्य कृते समागतघटनानां पूर्वानुमानं प्रस्तूयते। एवमेव यथा वरवधौ कुण्डलीमेलापकविचारः विवाहार्थं क्रियते, तथैव गृहगृहेशयोरपि मेलापकविचारः भवति। पिण्डानयनस्य विधिः इष्टायनक्षत्रकल्पनापूर्वकं विद्यते। तत्र पिण्डात् गृहस्य आय, नक्षत्र, राशि, व्यय, अंश, वार, तिथ्यादीनां साधनमपि भवति। एते सर्वे ज्योतिषस्य विषयाः सन्ति, येन गृहस्य शुभाशुभत्वं विचार्यते। वस्तुतः ज्योतिषशास्त्रं कुण्डलीमाध्यमेन
मनुष्यस्य कर्मणः पङ्क्तिं तथैव व्यञ्जति यथा तमसि द्रव्याणि दीप। अनेन कारणेन गृहवास्तुनिर्माणे जन्मकुण्डल्याः आवश्यकता महत्त्वं च स्पष्टमेव। ततः गृहवास्तुनिर्माणे ज्योतिषशास्त्रतः अनेकानि ग्राह्यतत्त्वानि सन्ति। सर्वप्रथमं तु जन्मकुण्डलीतः गृहनिर्माणस्य योगायोगविचारः, जन्मकुण्डलीतः गृहस्य शुभाशुभत्वज्ञानं, जन्मकुण्डलीतः भूमिभवनादिसुखप्राप्तियोगज्ञानं प्रभृतयः विचारः गृहवास्तुनिर्माणात् प्रागेव क्रियते। ग्रामवासे शुभाशुभत्वदिशाज्ञाने, भूखण्डस्य शुभाशुभत्वपरीक्षणे च ज्योतिषस्य आवश्यकता भवति एव। तत्पश्चात् वास्तुनिर्माणयोजनान्तर्गतं पिण्डसाधनं। तस्मात् गृहस्य आय व्यय नक्षत्र राशि तिथि वार योगादीनां साधनं ज्योतिषशास्त्रसम्बद्धम् अस्ति। गृहगृहेशयोः मेलापकविचारे प्रायः तथा एव विचारः क्रियते यथा विवाहमेलापके भवति। तदनन्तरं कालविधानं तु सम्पूर्णतया ज्योतिषशास्त्रस्य अधीनं वर्तते। शिलान्यास, गृहारम्भ, वृक्षछेदन, वृक्षारोपण, द्वारस्थापना, गृहप्रवेशादि मुहूर्तविचारः ज्योतिषशास्त्रं विना कथं सम्भवन्ति। गृहवास्तुनिर्माणसमये भवनाकृतिविचारे, कक्षदैर्घ्यविस्तारोच्छायादि प्रमाणे, द्वारप्रमाणविचारे, शालाप्रमाणादिविचारे च यत्र तत्र ज्योतिषशास्त्रस्य आवश्यकता भवत्येव। वास्तुशास्त्रे अपि पिण्डादिसाधनार्थं मेलापकाय च ग्रहनक्षत्रस्य आवश्यकता भवति। अत्र तु निवासेच्छुकः नरः स्वनामनक्षत्रानुसारेण गृहस्य शुभनक्षत्रस्य चयनं पूर्वमेव कर्तुं शक्नोति। अपि च विवाहमेलापकवत् गृहनक्षत्र गृहेशनक्षत्रयोः मेलापकं दृष्ट्वा स्वस्य कृते शुभत्वं प्राप्तुं शक्यते। केषाञ्चित् विदुषाम् अभिमतम् अस्ति यत् गृहनक्षत्रस्य आधारेणैव गृहस्य नामकरणं भवेत्। अनेन प्रकारेण गृहनक्षत्रस्य कल्पनायाः गृहक्षेत्रफलमपि स्वेच्छानुसारेण भवितुं शक्यते। तत्र गृहनक्षत्रकल्पनायां शुभनक्षत्रस्य चयनं निम्नाधारेण करणीयं। यथा कृत्तिका, रोहिणी, मृगशिरः एतानि नक्षत्राणि यदि ग्रहनक्षत्रं स्यात् तर्हि उद्वेगः लभ्यते। आर्द्रा, पुनर्वसु, पुष्य नक्षत्राणि पुत्रप्रदानि सन्ति। आश्लेषा, मघा, पूर्वा, फाल्गुनी नक्षत्राणां मध्ये धनप्राप्तिः। उत्तरा, फाल्गुनी, हस्तचित्रा नक्षत्राणि तु शोकप्रदानि सन्ति। स्वाति, विशाखा, अनुराधा नक्षत्राणि तु शत्रुभयप्रदानि सन्ति। ज्येष्ठा, मूलं, पूर्वाषाढ़ नक्षत्राणि तु राजभयप्रदानि सन्ति। उत्तराषाढ़, श्रवण, धनिष्ठा नक्षत्राणि तु मृत्युप्रदानि सन्ति। शतभिषा, पूर्वभाद्रपदा, उत्तरभाद्रपद नक्षत्राणि तु सुखप्रदानि सन्ति। रेवती, अश्विनी, भरणी एतानि नक्षत्राणि तु प्रवासप्रदानि सन्ति। वास्तुशास्त्रे नक्षत्राणाम् आधारेण राशिकल्पना निम्नप्रकारेण प्राप्यते। यथा अश्विनी, भरणी, कृत्तिका एतेषां नक्षत्राणां मेषराशिः, रोहिणी, मृगशिरे नक्षत्रे वृषः राशि, आर्द्रा, पुनर्वसु नक्षत्रे मिथुनः राशि, पुष्य, आश्लेषा नक्षत्रे कर्कराशिः, मघा, पूर्वा, फाल्गुनी, उत्तरा, फाल्गुनी नक्षत्राणि सिंहराशि, हस्तचित्रा नक्षत्रे कन्या राशि, स्वाति, विशाखा नक्षत्रे तुला राशि, अनुराधा, ज्येष्ठा नक्षत्रे वृश्चिक राशि, मूल, पूर्वाषाढ़, उत्तराषाढ़ नक्षत्राणि तु धनुराशिः, श्रवण, धनिष्ठा नक्षत्रे मकर राशि, शतभिषा, पूर्व भाद्रपद नक्षत्रे कुंभ राशि, उत्तरा भाद्रपद रेवती नक्षत्रे मीन राशि। ततः विवाह मेलापकवत् गृहगृहेशयोः मेलापकविचारोऽपि करणीयः। अत्र ध्यातव्यम् अस्ति यत् गृहगृहेशयोः एकमेव नक्षत्रं मृत्युकारकं भवति। यथोक्तं वसिष्ठेन गृहगृहेशयोरुभैक्यं मृत्युश्चान्यमेन तु गृहेशस्य वदेन्नित्यं वसिष्ठो मुनिरब्रवीत्। वास्तुराजवल्लभे केषाञ्चित् नक्षत्राणां मध्ये मिथा शत्रुता कथिता अस्ति। यथा उत्तरा फाल्गुनी नक्षत्रस्य अश्विनी नक्षत्रेण साकं, स्वाति नक्षत्रस्य भरणी नक्षत्रेण सह, रोहिणी नक्षत्रस्य उत्तराषाढ़ नक्षत्रेण सह, श्रवण नक्षत्रस्य पुनर्वसु नक्षत्रेण सह, चित्रा नक्षत्रस्य हस्त नक्षत्रेण सह, पुष्य नक्षत्रस्य आश्लेषा नक्षत्रेण सह, ज्येष्ठा नक्षत्रस्य विशाखा नक्षत्रेण सह शत्रुता वर्तते। उपर्युक्त नक्षत्र शत्रुता राजभवने, गृहे, आसने, शय्यायां निर्माणे वर्जितव्या। अथ यथा विवाहमेलापके अष्टकूटविचारः प्रसिद्धः तथैव अत्रापि विचारः करणीयः। तत्र अष्टकूटानि सन्ति। वर्णो वश्यं तथा तारा, योनिश्च ग्रहमैत्रकं,
गणमैत्रं भकूटं च नाड़ी चैते गुणाधिकाः। सर्वप्रथमम् अस्ति वर्णकूटं। द्विजाजशालिकर्कटास्ततो नृपाविशोऽङ्घ्रिजाः वरश्च वर्णतोऽधिका वधुर्न शस्यते बुधैः। अर्थात मेष सिंह धनु राशि क्षत्रिय, वृषकन्या मकरः वैश्यः, मिथुन तुला कुंभ शूद्रः तथा च कर्क वृश्चिक मीन राशि ब्राह्मणः ज्ञेयः। अनेन प्रकारेण वधूवरयोः राश्योः वर्णौ ज्ञात्वा वरस्य वर्णतो ब्राह्मणाधिकात् वधूरधिका न शस्यते किन्तु हीना समा वा शस्यते। अत्र गृहमेलापके वधूवरयोः स्थाने क्रमशः गृहगृहेशयोः वर्णौ ज्ञेयौ। द्वितीयमस्ति वस्यकूटं। हित्वा मृगेन्द्रं नरराशिवश्यः सर्वे तथैषां जलजास्य भक्ष्याः सर्वेऽपि सिंहस्य वशे विनालिं ज्ञेयं नराणां व्यवहारतोऽन्यत्। वस्तुतः मिथुन कन्या तुलः धनुः पूर्वार्धं च इमे राशयः द्विपदसंज्ञकाः। मेष सिंह वृषः धनु उत्तरार्धं मकरस्य पूर्वार्धं च इमे चतुष्पदसंज्ञकाः। वृश्चिक राशिः सरीसृपः, कर्कराशि कीटसंज्ञकः, मकरस्य उत्तरार्धं मीनकुम्भराश्यश्च जलचरसंज्ञकः ज्ञेयः। ततः तृतीयमस्ति ताराकूटं। कन्यऋक्षाद्वरभं यावत् कन्याभं वरभादपि गणयन्नवहृच्छेषे त्रिष्वद्रीभमसत्मृतम्। अर्थात कन्या जन्म नक्षत्रात् वर नक्षत्रं यावत् गणयेत् तथा वर नक्षत्रादपि कन्या नक्षत्रं गणयेत् ततो विशिष्टे अंके नवभिर्भक्ते यदवशिष्टं तच्च त्रिपञ्चसप्तमितं भवेत् तदा अशुभं भवति। अत्र गृहमेलापके कन्यावरयोः स्थाने गृहगृहेशयोः नक्षत्रविचारः करणीयः। योनिकूटम्। अश्विनीशततारकयोः अश्वः, स्वातिहस्तयोः महिषः, धनिष्ठापूर्वभाद्रपदयोः सिंहः, भरणीरेवत्योः गजः, पुष्यकृतिकयोः मेषः, श्रवणपूर्वाषाढयोः वानरः, उत्तराषाढाभिजितोः नकुलः, मृगशिररोहिण्योः सर्पः, ज्येष्ठानुराधयोः हरिणः, मूलाद्रयोः कुक्कुरः, पुनर्वश्वाश्लेषयोः मार्जारः, मघापूर्वफल्गुन्योः मूषकः, विशाखाचित्रयोः व्याघ्रः, उत्तराफल्गुनी उत्तराभाद्रपदयोः गहुयोनि ज्ञेयः। तत्र गोव्याघ्रयोः, महिषाश्वयोः, कुकुरमृगयोः, सिंहगजयोः, वानरमेषयोः, मूषकमार्जारयोः, नकुलसर्पयोश्च परस्परं महावैरं ज्ञेयम्। ततः अस्ति गृहमैत्रीकूटं। सूर्यस्य भौमगुरुचन्द्रः मित्राणि, बुधः समः, शनिशुक्रौ शत्रु वर्तेते। चन्द्रस्य बुधसूर्यौ मित्रे, भौमगुरुशुक्रशनिश्चराः समाः, शत्रुरभावश्चास्ति। भौमस्य चन्द्रगुरुसूर्यः मित्राणि, शुक्रशनिश्चरौ समौ, बुधः शत्रुः अस्ति। बुधस्य शुक्रसूर्यौ मित्रे, गुरुभौमशनयः समाः, चन्द्रश्च शत्रुः। गुरुः सूर्यचन्द्रभौमः मित्राणि, शनिः समः, बुधशुक्रौ शत्रु वर्तेते। शुक्रस्य बुधशनि मित्रे, भौमगुरु समौ, चन्द्रसूर्यौ च शत्रुस्तः। शनेः शुक्रबुधौ मित्रे, गुरुः समः, सूर्यचन्द्रभौमः शत्रवः सन्ति। ततः अस्ति गणकूटं। मघा, आश्लेषा, धनिष्ठा, ज्येष्ठा, मूल, शतभिषा, कृत्तिका, चित्रा, विशाखा एतेषां नक्षत्राणां राक्षसगणः। पूर्वात्रयम्, उत्तरात्रयं, रोहिणी, भरणी, आद्रा नक्षत्राणां मनुष्यगणः। तथा च अनुराधा, पुनर्वसु, मृगशिरा, श्रवण, रेवती, स्वाति, हस्त, अश्विनी, पुष्य नक्षत्राणां देवगणः जानीयात्। निज निज गण मध्ये अत्युत्तमा प्रीतिः, देवमनुजयोः मध्यमा प्रीतिः, असुरमनुजयोः मृत्युः, असुरदेवयोः वैरम् इति ज्ञेयम्। ततः अस्ति सप्तमं भकूटम्। मृत्युषडाष्टके ज्ञेयो पत्यहानिर्नवात्मजे, द्विर्द्वादशे निर्धनत्वं द्वयोरन्यत्र सौख्यकृत्। अर्थात गृहगृहेशयोः राशयोः परस्परं षष्ठाष्टमराशित्वे सति मृत्युर्ज्ञेयः। एवं नवपञ्चमे सति सन्ततिहानि, द्विर्द्वादशे सति दारिद्र्यं जानीयात्। अन्ते अस्ति नाडीकूटं। ज्येष्ठा, मूल, आर्द्रा, पुनर्वसु, शतभिषा, पूर्वाभाद्रपद, उत्तराफाल्गुनी, हस्त, अश्विनी नक्षत्राणाम् आदिसिंहकनाडी। मृगशिरा, चित्रा, अनुराधा, भरणी, धनिष्ठा, पूर्वाषाढ़ा, पुष्य, पूर्वाफाल्गुनी, उत्तराभाद्रपद नक्षत्राणां मध्यसिंहकनाडी। तथा च स्वाति, विशाखा, कृत्तिका, रोहिणी, आश्लेषा, मघा, उत्तराषाढ़ा, श्रवण,
रेवती नक्षत्राणाम् अन्त्यसंज्ञक नाड़ी भवति। विवाहमेलापके तु वरकन्ययोः एका नाड़ी अप्रशस्ता भवति, किन्तु गृहमेलापके गृहगृहेशयोः एका नाड़ी प्रशस्ता भवति। यथोक्तं बृहद्वास्तुमालायां सर्वं विवाहवज्ञेयं विपरीता तु नाडिका एकनाडे यदा यातस्त्वन्यमेव न चिन्तयेत्। अपि च आवृत्तिभिर्भयस्त्रिभिरस्विमाद्यं क्रमोत्क्रमासङ्गणयेद्दुडूनि यदेकपर्वण्युभयोश्च हर्म्या हरमेशयोर्भेर्ति शुभं तदा स्यात्। पूर्वोक्त श्लोकानुसारेण तु गृहगृहेशयोः एकनाडी अतिप्रशस्ता। द्वयोः एकनाड्याम् अन्यकूटविचारस्य आवश्यकता नास्ति, परन्तु अष्टकूटानां योगः अष्टादशाभ्यः अधिके सति एव उत्तमगृहमेलापकं ज्ञेयम्। अत्र मेलापके गृहेशस्य जन्मराशिप्रधानत्वम् अथवा नामराशिप्रधानत्वम् इति विषये बृहद्वास्तुमालायां कथितमस्ति। देशग्रामगृहज्वरव्यवहृति द्यूतेषु दाने मन्त्रे च सेवा काकणी वर्ग संगर पुनर्भूमेलके नामभम्। अपि च तत्रैव देशे ग्रामे गृहे युद्धे सेवायां व्यवहारके नामराशिः प्रधानत्वं जन्मराशिं न चिन्तयेत्। अनेन स्पष्टं यत् गृहमेलापके गृहेशस्य प्रसिद्धनामानुसारेण राशिः स्वीकरणे। अथ जन्मकुण्डली द्वारा गृहनिर्माणस्य युगायुगविचारः कथं क्रियते अस्मिन् विषये किञ्चित् वच्मि। जातकः स्वजीवने भूमिसुखं भवनसुखं च प्राप्स्यति न वा, एतादृशानां प्रश्नानां विचारः जातकग्रन्थेषु विस्तारेण कृतः। तत्र अनेकविधयोगानां चर्चा मिलति, येषु केचन महत्त्वपूर्णयोगाः अधो लिखिताः वर्तन्ते। सर्वप्रथमं भूमिभवनसुखस्य अप्राप्तियोगः। यदि चतुर्थेशः नीचराशौ शत्रुराशौ वा भूत्वा कालाग्निशूल अंतकानां षष्ट्यंशेषु कुत्रचित् स्थितः स्यात् तदा भूमिभवनसुखं न भवति। यदि जातकस्य कुण्डल्यां चतुर्थेशः निर्बलः स्यात् अपि च पापग्रहे युतः दृष्टः स्यात् तदा अपि भवनादिसुखं न मिलति। यदि चतुर्थेशलग्नेशौ परस्परं शत्रुः स्यातां तदापि भवनादिसुखं न मिलति। यदि चतुर्थस्थाने द्वौ पापग्रहौ अथवा अधिके पापग्रहाः स्युः तेषाम् उपरि च पापग्रहाणां दृष्टिरपि स्यात् तदापि गृहभवनादिसुखं न मिलति। यदि चतुर्थभावे शनिः स्यात् तथा च चतुर्थेशः त्रिकस्थानेषु अर्थात् षष्ठाष्टम द्वादश भावेषु मध्ये कुत्रापि स्थितः स्यात् तदा अपि भवनादिसुखं न मिलति। यदि जन्मकुण्डल्यां चतुर्थेशः अष्टमे स्यात् तथा च षष्ठेशः चतुर्थभावे भवेत् तदापि गृहभवनादिसुखं न मिलति। यदि कुण्डल्यां द्वितीयेश चतुर्थेश द्वादशेशः एते त्रिकभावेषु संस्थिताः स्युः तदापि भवनादिसुखं न मिलति। यदि दशमेशः पापग्रहेण सह चतुर्थभावे स्यात् तथापि गृहभवनादिसुखं न मिलति। दशमेश अष्टमेशाभ्यां सहैव एकस्मिन् भावे यदि जन्मकुण्डल्यां स्यात् अपि च क्रूरांशके मृत्युकर षष्ठंशे वा दशमेश स्यात् तदापि भवनादिसुखं न मिलति। यदि चतुर्थेश भौमौ नीचस्थौ पापयुक्तौ पापदृष्टौ पापमध्यस्थौ वा स्यातां तदापि भवनादिसुखं न मिलति। यदि चतुर्थेशः द्वितीयभावे स्थितो भवेत् अपि च स निर्बलपापक्रान्तः स्यात् तदापि भवनादिसुखं न मिलति। जातकस्य कुण्डल्याम् उपर्युक्तयोगेषु भूमिभवनादिसुखं प्रायः न भवति। अधुना केचन ये प्रसिद्धाः भूमिभवनादिसुखप्राप्तियोगाः सन्ति तान् अत्र वच्मि। यदि जन्मकुण्डल्यां चतुर्थभावे शुभग्रहः स्यात्, चतुर्थेशः शुभग्रहेण सह स्यात्, चतुर्थभावस्य कारकग्रहोऽपि शुभस्थाने स्यात् तदा भवनादिसुखं मिलति। चतुर्थेशः बलिः स्यात् तस्य च लग्नेशेन सह मैत्री भवेत् तदापि भूमिभवनादिसुखं मिलति। केन्द्रेषु त्रिकोणेषु च बलिग्रहः स्यात् अपि च चतुर्थेशः उपचयस्थानेषु स्थितो भवेत् तदापि भवनादिसुखं मिलति। तृतीयभावे शुभग्रहः भवेत् अपि च चतुर्थेशः बलिः स्यात् तदा जातकः गृहभवनादिसुखं प्राप्नोति। चतुर्थेशः लग्ने त्रिकोणे वा शुभग्रहे स्यात् तदापि जातकः भवनादिसुखं प्राप्नोति। यदि बलि चतुर्थेशः द्वादशभावे भवेत् तदा जातकः पुरातनगृहं प्राप्नोति। चतुर्थभावस्य कारकः ग्रहः त्रिकोणे स्यात् अपि च चतुर्थेशः पारावत् गोपुरादिषु स्थितः स्यात् तदा प्रासादं लभ्यते। तृतीये शुभग्रहो भवेत्
चतुर्थेश लग्नेशौ च बलयुक्तो भवेतां तदा भव्यगृहं लभ्यते। चतुर्थेशः पारावतांशे गोपुरांशे वा स्यात् तस्योपरि च गुरुचन्द्रयोः दृष्टिः स्यात् तदा अपि भव्यगृहं प्राप्नोति जातकः। चतुर्थभावस्योपरि चन्द्रबुधगुरुशुक्राणां मध्ये कयोश्चित् द्वयोः ग्रहाणां दृष्टिः स्यात् तत्र चतुर्थे पावग्रहः न भवेत् तदापि भव्यगृहं प्राप्नोति जातकः। चतुर्थभावकारको शुभग्रहे युतः दृष्टो वा स्यात् तदापि भूमिभवनादिसुखं प्राप्यते। कारकांशकुण्डल्यां चतुर्थे चन्द्रः अथवा शुक्रः उच्चराशिगतो ग्रहो वा स्यात् तदापि भूमिभवनादिसुखं प्राप्यते। कारकांशकुण्डल्यां चतुर्थे भावे सूर्यः स्यात् तदा घासादिभिः निर्मितगृहस्य प्राप्तिः स्यात्। कारकांशकुण्डल्यां चतुर्थे भावे गुरुः स्यात् तदा काष्ठादिभिः निर्मितगृहस्य प्राप्तिः स्यात्। कारकांशकुण्डल्यां चतुर्थे भावे बुधः स्यात् तदा सामान्यगृहस्य प्राप्तिर्भवति। चतुर्थभावा बुधेन युतः दृष्टो वा स्यात् अपि च चतुर्थेशः बली स्यात् तदा भव्यभवनं मिलति। कारकांशकुण्डल्यां चतुर्थे भावे शुभग्रहः दृष्टः शनिः स्यात् तदा आयशादि निर्मित दृढभवनस्य प्राप्तिः कथनीया। लग्नेशः चतुर्थे एवं च चतुर्थेशः लग्ने स्यात् द्वाविव बलयुक्तो भवेतां तदा सुन्दरभवनस्य प्राप्तिर्भवति। चतुर्थेश पंचमेशयोः चतुर्थेश नवमेशयोः अथवा चतुर्थेश एकादशेशयोः मध्ये परिवर्तनयोगः स्यात् तदा भव्यभवनस्य प्राप्तिः भवति। द्वितीयेश एकादशेशौ चतुर्थे एवं च चतुर्थेशः दशमे स्यात् तदा अपि भूमेः भवनस्य लाभः कथनीयः। लग्नेश चतुर्थेशौ एकस्मिन् केन्द्रे शुभग्रहदृष्टौ भवेतां तदापि भवनस्य लाभः कथनीयः। लग्नेश द्वितीयेश चतुर्थेशः इमे यावद्भिः गृहे दृष्टाः स्युः तावन्ति गृहाणि लभ्यन्ते। सम्प्रति दशाविपाकेन ग्रहगोचरेण च गृहस्य युगायुगविचारः चिन्त्यते। जन्मकुण्डलीतः भूमिभवनादिप्राप्तियोगाः ज्ञायन्ते परन्तु कदा तेषां प्राप्तिः सम्भवति कस्मिन् काले च गृहप्राप्तिर्न भविष्यति इति ज्ञानार्थं ग्रहाणां दशान्तर्दशादयः अपि विचारणीयाः भवन्ति। चन्द्रस्य दशायां शुक्रस्य अन्तर्दशायां भूमिभवनयोः लाभः सम्भाव्यते। भौमस्य दशायां शुक्रस्य अन्तर्दशा यदा आगच्छति तदा भूमेः भवनस्य वा लाभो भवति। भौमस्य दशायाम् उच्चगतस्य अथवा मूलत्रिकोणगतस्य स्वराशिगतस्य वा शुक्रस्य अन्तर्दशायां मंदिर धर्मशालादि धार्मिकवास्तूनां जातकः निर्माणं करोति। गुरुः स्वोच्चे मूलत्रिकोणे स्वराशौ वा स्यात् अपि च तस्य चतुर्थेशेन सम्बन्धो भवेत् तदा तस्य दशान्तर्दशायां भवननिर्माणं भवति। गुरुः स्वोच्चे मूलत्रिकोणे स्वराशौ वा स्यात् अपि च तस्य चतुर्थेशेन सम्बन्धो भवेत् तदा गुरुः दशायां भौमस्य अन्तर्दशायाम् अपि भवननिर्माणं भवति। गुरुः स्वोच्चे मूलत्रिकोणे स्वराशौ वा स्यात् अपि च तस्य चतुर्थेशेन सम्बन्धो भवेत् तदा गुरोदशायां शनेः अन्तर्दशायां पुरातनभवनं मिलति अथवा तस्य जीर्णोद्धारो भवति। गुरुः स्वोच्चे मूलत्रिकोणे स्वराशौ वा स्यात् अपि च तस्य चतुर्थेशेन सम्बन्धो भवेत् तदा गुरुः दशायां बलि शुक्रस्य अन्तर्दशायां चलचित्रगृह भोजनालय विश्रामालय अतिथिगृहादि व्यावसायिकवास्तूनां निर्माणं भवति। बलि शुक्रस्य दशायाम् एवं शुभदृष्टचतुर्थेशस्य अन्तर्दशायाम् अपि भोजनालय विश्रामालय अतिथिगृहादि व्यावसायिकवास्तूनां निर्माणं भवति। चतुर्थेशस्य शुक्रस्य दशायां बुधस्य चन्द्रस्य वा अन्तर्दशायाम् उद्यानगृहस्य निर्माणं भवति। चतुर्थभावकारक भौमानां च दशान्तर्दशायां भवननिर्माणं भवति। अत्र एतादृशानां दशान्तर्दशानां विषये ज्ञास्यामः। यदि चतुर्थस्थपापग्रहस्य दशायां तस्य एव अन्तर्दशायां यदा चतुर्थस्थपापग्रहस्य दशायां तस्य एव अन्तर्दशा स्यात् तदा गृहप्राप्तिर्न भवति। शनि मंगल गुलिकासु मध्ये केनचित् युतेन चतुर्थेशस्य दशान्तर्दशायाम् अपि गृहप्राप्तिः भूमिप्राप्तिः वा बाधते। त्रिकभावे स्थितस्य चतुर्थेशस्य दशान्तर्दशायाम् अपि भूमेः भवनस्य वा सुखं न लभते। वस्तुतः उपर्युक्त योगदशादीनां माध्यमेन जातकस्य भाग्ये भूमिभवनादि सुखमस्ति न वा इति अनुमीयते। वस्तुतः सुखशब्दस्य अर्थः व्यापकः। भवनसुखान्तर्गतं जातकेन सह पारिवारिकसदस्यानाम् अपि शारीरिक मानसिक
व्यावसायिक सामाजिकादि सुख शांति विषये कष्ट विषये वा ज्योतिषशास्त्रं विचारयति। तत्र जन्मराशितः प्रोक्त निषिद्ध स्थान स्थितेदानीन्तन ग्रहवशेन शुभाशुभ निरूपणं गोचरः इत्युच्यते। ग्रहाणां गोचरफल ज्ञानार्थं ग्रहाणां जन्मराशितः शुभ वेदस्थानानि प्रदत्तानि सन्ति। अत्र पितुः सुतस्य वेदं न जानीयात्, यथा सूर्यस्य शनिना सह चन्द्रस्य बुधेन सह पित्रा पुत्र संबन्धत्वात् वेदं न भवति। एवमेव विपरीतवेदात् दुष्टग्रहोऽपि शुभदः स्यात्। अनेन प्रकारेण गोचरफलवशात् शुभाशुभं विज्ञेयं, शुभे सति गृहादियोगः प्रबलो भविष्यतीति। जन्मकुण्डलीतः ग्रहसुखस्य पूर्वानुमानं कथं करणीयम् इति विषये किञ्चित् वच्मि। उपरि लिखितेन भूमिप्राप्ते गृहनिर्माणस्य च योगायोगविचारेण ज्ञातं यत् जन्मकुण्डलीतः शुभाशुभयोगाः विचारणीयाः भवन्ति। तदनन्तरं शुभयोगकृतग्रहाणां विशेषतः चतुर्थस्थग्रहाणां चतुर्थेशग्रहस्य चतुर्थभावकारकग्रहस्य दशान्तरदशायां भूमिभवनादिप्राप्तिकालः अवगम्यते। यतः शुभयोगे सत्यपि ग्रहः स्वदशाभुक्तिष्वेव योगस्य फलं ददति, अपि च तत्र तात्कालिकग्रहगोचरस्य विचारोऽपि आवश्यकः, यतः ते तु योगानां शुभत्वफलं न्यूनाधिकं कृत्वा सुप्रभावं प्रदर्शयन्ति। यथा शनिः गोचरवशात् यस्मिन् राशौ भवति तेन साकं पृष्ठाग्रिमराशि अपि स्वप्रभाववशात् प्रभावितं करोति। अनेन प्रकारेण एकराशि प्रायः सार्धसप्ताब्दपर्यन्तं शनिना प्रभावितो भवति। शनेः स्थितिः यदि जन्मकुण्डल्यां शुभप्रदा दृश्यते तदा गोचरे अपि सः किञ्चित् शुभफलं तु अवश्यमेव दास्यति। जन्मकुण्डल्याम् अशुभप्रदे सति गोचरवशादपि सः अधिकम् अशुभफलं प्रदास्यति। अनेन प्रकारेण जन्मकुण्डली दशान्तरदशा गोचरविचाराणां च समालोडनं कृत्वा गृहसुखस्य पूर्वानुमानं करणीयम्। अस्मिन् पाठ्यांशे ग्रहवास्तु ज्योतिषशास्त्रस्य च परस्परसम्बन्धविषये विस्तरेण चर्चा जाता। अत्र भवद्भिः ज्ञातं यत् गृहवास्तु निर्माणे पदे पदे एव ज्योतिषशास्त्रस्य आवश्यकता भवत्येव। यद्यपि जन्मकुण्डली तु होराशास्त्रान्तर्गतम् अस्ति, गृहवास्तुनिर्माणं तु संहितास्कन्धान्तर्गतम् अस्ति, परन्तु अनयोः मध्ये एकः विशेषः सम्बन्धः अस्ति, अङ्ग-अङ्गीभावसम्बन्धः। यतः वास्तुशास्त्रं तु ज्योतिषशास्त्रस्य अङ्गमेव अस्ति। अत्र भवद्भिः विस्तरेण पठितं यत् केषु योगेषु भूमिभवनादिसुखप्राप्तिर्भवति, केषु योगेषु च भूमिभवनादिसुखं न प्राप्यते। एवमेव दशा अन्तर्दशा माध्यमेन अपि कथं ग्रहभवनादिसुखप्राप्तिकालः ज्ञायते इदमपि भवद्भिः ज्ञातम्। ग्रहगोचरवशात् कथं शुभाशुभज्ञानं करणीयं, ग्रहसुखप्राप्ति कथं ज्ञायते इत्यपि भवद्भिः पठितम्। अत्र ज्योतिषशास्त्रानुसारेण तु ग्रहवास्तुकर्मणि सर्वत्र एव ज्योतिषशास्त्रस्य आवश्यकता भवत्येव इति तु स्पष्टमेव अस्ति। मन्ये अस्य पाठस्य अध्ययनेन ग्रहवास्तु ज्योतिषशास्त्रयोः सम्बन्धविषये भवद्भिः सम्यक् रूपेण ज्ञानं सम्प्राप्तं। भवतीनां च धन्यवादः।